श्रीसुब्रह्मण्यो देवता, श्रीसुब्रह्मण्यस्वाమి देवता परिपूर्ण अनुग्रह प्रसादेन सर्वारिष्ट निवारण सर्वाभीष्टसिद्ध्यर्थम् आयुरारोग्याभिविद्या उद्योग ऐश्वर्याभिवृद्ध्यर्थं जपे विनियोगः। करन्यासं अंगन्यासं। ॐ वं अंगुष्ठाभ्यां नमः। ॐ चं तर्जनीभ्यां नमः। ॐ बं मध्यमाभ्यां नमः। ॐ वं अनामिकाभ्यां नमः।